मे हृदयस्ते जनार्दन। सचंदन द्रवाख्य भक्तृत पुष्पांजलि समर्पयामि। प्रभुवे निवेदयामि नमस्करामि। ओं गणगणान्तं गणपतिं भवामहे, बृहन्तं प्रेमतिं भवामहे, निधिनां निधिपतिं भवामहे। वस्सो मम भूर्भुवस्य महागणाधिपतये नमो नमः। ओं भूरसे भूमिरसे धितिरसे विश्वधायं रुचिदतिमाङ्गिसः। ओं धेनुवानं धेनुयज्ञं धेनुयज्ञनां धेनुयज्ञवतिं श्रीमहागणाधिपतये नमो नमः। ओं गन्धाधरदुराधस्यं नृत्यपृष्ठाकरे श्रेणी ईश्वरे सर्वभूतात्मं तामिहोपयोस्रं श्रेयश्चतेश्च लक्ष्मीसपत्नाहोरात्रे पार्श्वनक्षत्राणि रूपमैशानं इष्टनिशानं सर्वलोकमैशानं श्रीमहालक्ष्मीदेवी पुष्पं समर्पयामि। कलशस्य मुखे रुद्रकण्ठे विष्णु प्रकीर्तितः, अधश्चदिते ब्रह्मा मध्ये मातृणं सुता, कुसरसागर सप्त सप्तदीपाश्च मेदिनी, उदरे सर्वतीतानि चिन्तयितं प्रपूज्यते। सिद्धिविनायक पञ्चघटदं तव चरणारविन्द भक्तिपुष्पाञ्जलि समर्पयामि। ओं गणगणान्तं गणपतिं भवामहे, बृन्दं प्रेमतिं भवामहे, निधिनां निधिपतिं भवामहे। वस्सोमं भूर्भुवस्य महागणाधिपति नमः। नत्रागच्छ। ओं वरुणाय नमः। ओं वरुणाभयामित्रागच्छ। ओं इन्द्रादिदशदिवपालाय नमः। इन्द्रादिदशभामित्रागच्छ। सूर्यादिनवग्रहदेवताय नमः। सूर्यादिनवग्रहधामित्रागच्छ। ओं रामदेवताय नमः। ओं रामदेवतायामित्रागच्छ। ओं यः गच्छ यः तिष्ठ तिष्ठानुवृतः समस्त भक्तमानक्रमणदिष्ट पूर्वकामनार्थे सकल दुरित ग्रहरिष्ट खण्डनार्थे।